येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यम्। श्रौत्रादन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तौष्टूयमानोऽप्यगुणो विदुर्विजयतेतराम्। इदानीम् आरम्भं कुर्मः। स्क्रीन् शेर् करिष्यामि। इदं सूत्रम् अस्माभिः आरब्धव्यमस्ति। सिद्धान्तकौमुद्यां पश्य किञ्चित् दीर्घं सूत्रमस्ति 3116। पश्यतु अत्र बहवः शब्दाः सन्ति। तत्र अलं कृञ् निराकृञ् प्रजन उत्पच उत्पत उन्मत रुचि अपत्रप वृत्तु वृद्धु सहचरः इति एकः शब्दः। इष्णुच् इति अपरः शब्दः। तत्र किं किमस्ति इति पश्यामः। दीर्घं सूत्रम् उच्चारणं पुनरपि एकवारम्। इष्णुच् इष्णुच् इति प्रत्ययविधायकम्। इति तत्र सूत्रमस्ति। अलङ्कृञ् अलम् उपसर्गपूर्वक कृ धातु। निराकृञ् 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 इत्युक्ते तत्र निर आ उपसर्गपूर्वक कृञ् धातु। प्र उपसर्गपूर्वक जन धातु। उत्पूर्वक पच धातु उत्पच। उत्पूर्वक पत धातु। उत्पूर्वक मद धातु रुचि। अप पूर्वक त्रप धातु। व्रत व्रथु सह अनन्तरं चर। एतेभ्यः धातुभ्यः कर्तरि इष्णुच् प्रत्ययः भवति इति अस्ति। एतेभ्यः धातुभ्यः कर्तरि इष्णुच् प्रत्ययः भवति। इष्णुच् इति एकः प्रत्ययः। भवन्तः अलङ्करिष्णुः इत्यादि शब्दान् श्रुतवन्तः स्युः। वर्धिष्णुः वर्धिष्णुर्भवा इत्यादि वयम् आशीर्वादार्थे वयं वदामः। वर्धिष्णुर्भवा कस्मिन् अर्थे भवन्ति एते? एषः प्रत्ययः तच्छील तद्धर्म तत्साधुकारी इत्यर्थे भवति। तच्छी आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति वयं पूर्वम् उक्तवन्तः। तद् क्विप् प्रत्यय विधायक तद् आक्वे पर्यन्तम् इति तत्र क्वे पर्यन्तम् इति अस्ति। तेन कारणेन तत्तु अधिकारः अस्ति। अयम् अधिकारः अस्ति। किं? तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु एतेभ्यः धातुभ्यः इष्णुच् प्रत्ययः भवति इति सूत्रार्थः। तत्र पश्यामः। सूत्रार्थं पश्यतु। अत्र एकवारं पुनरपि अलङ्कृञ् निराकृञ् प्रजन उत्पच उत्पत उन्मद रुचि अपत्रप व्रथु वृथु सह चर। एतेभ्यः धातुभ्यः तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कः प्रत्ययः भवति? इष्णुच् प्रत्ययः भवति इति सूत्रार्थः। इष्णुच् इति कृत् प्रत्ययः। इष्णुच् इति कृत् प्रत्ययः। तत्र एतस्य प्रयोगं वयं पश्यामः इदानीं कथं भवति इति। इष्णुच् प्रत्ययस्य प्रयोगः कथं भवति इति। इष्णुच् इति प्रत्ययः भवति। तर्हि इष्णुच् प्रत्यये तत्र किं भवति? चकारः इत्संज्ञकः भवति। अन्तिमचकारः इत्संज्ञकः भवति।
इष्णु इति अवशिष्येत इष्णुच् प्रत्यये सूत्रार्थं पश्यामः काशिकायाम् अलङ्कृण्यादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु इष्णुच् प्रत्ययः भवति कर्तरि अस्ति कर्तृर्थे अस्ति अलङ्करिष्णुः निराकरिष्णुः प्रजनिष्णुः उत्पजिष्णुः इत्यादि रूपाणि भवन्ति अपत्रभिष्णुः वर्तिष्णुः वर्धिष्णुः सहिष्णुः चरिष्णुः इत्यादि इत्यादि तत्र रूपाणि भवन्ति सिद्धान्तकौमुद्यां तु विशेषतया अर्थविवरणं नास्ति अर्थः स्पष्टः अस्ति इति कृत्वा तत्रापि एवमस्ति अलङ्कृतेर् तत्र इष्णुच् इति अस्ति अत्रापि उदाहरणानि दत्तानि सन्ति बालमनोरमायां येभ्यः तच्छीलादिषु कर्तृषु इष्णुच् स्यात् इति सूत्रार्थः दत्तः तत्र एवमस्ति द्वन्द्वसमासः समाहारद्वन्द्वः अलङ्कृण्य निराकृण्य च प्रजनश्च उत्पदस्य एवमेवं च च च च इति करणीयं तेषां समाहारद्वन्द्वः तत्र समाहारद्वन्द्वः तस्मादिति पञ्चमी एकवचनमस्ति तद् पञ्चमी एकवचनमस्ति तत्र प्रथमशब्दः द्वितीयशब्दः इष्णुच् प्रथमशब्दः इति तत्र सूत्रविवरणं तावत् पर्याप्तम् इति मन्ये तावदेव आवश्यकं तत्र प्रक्रिया अत्र तु प्रक्रिया वा अर्थः वा दत्तः अस्ति तत्र अलङ्करिष्णुः इति प्रथमम् अलङ्कारं करोति अलङ्करिष्णुः विष्णुः अलङ्करिष्णुः यदा यः अलङ्कारप्रियः भवति विष्णुः तेन अलङ्करिष्णुः इति वदति यदा यः कोऽपि वा सर्वदा अलङ्करिष्णुः इति भवेत् कदाचित् कथं भवति स्त्रीलिङ्गे इति न जानामि कारणम् अलङ्करिष्णुः पुल्लिङ्गशब्दात् अपेक्षया तस्य स्त्रीलिङ्गशब्दः अत्यधिकं योग्यः भवति अधिकप्रचारः भवेत् अलङ्करिष्णुः इति अस्ति तर्हि तत्र अलङ्करोति तच्छीलः अलङ्करोति तच्छीलः अलङ्कारं करणम् अलङ्कारकरणं यस्य स्वभावः अस्ति शीलमस्ति सः इत्यर्थे अलङ्करिष्णुः इति प्रयोगः अलङ्करिष्णुः इति भवति तत्र अनेन सूत्रेण अलम् इति उपसर्गपूर्वक कृ धातु तत्र नदी वहति तत्र पश्यामः अलम् इति उपसर्गः अलम् इति शब्दः उपसर्गः नास्ति अलम् इति अव्ययपूर्वक अलम् इति अव्ययपूर्वक कृ धातु इति अस्ति तस्मात् तच्छील तद्धर्म तत्साधुकारेषु अर्थेषु इष्णुच् प्रत्ययः भवति इष्णुच् प्रत्ययः भवति राइट इष्णुच् प्रत्यये किम् अवशिष्यते केवलं प्रथमम् उदाहरणं किञ्चित् विस्तरेण दर्शयामि कृ अनन्तरं इष्णु भवति राइट अलम कृ इष्णु अग्रे प्रक्रिया इदानीं प्रक्रियाकरणं भवतां कार्यमस्ति अहम् इदानीं भवन्तः वदन्ति कारण इदानीं बहु अभूत् अहं वदन् अस्मि इदानीं किं भवति आर्धधातुकसंज्ञा सार्वधातुक अर्धधातुकयोः इति सूत्रेण किं भवति तत्र गुणः भवति खलु तर्हि विष्णु इति इष्णु इति भवति इदानीं किं भवति विसर्ग अलम् इति अस्ति खलु अलम् इत्यस्य तत्र किं भवति अलम् इत्यस्य वस्तुतः अलम् इत्यस्य केन सह कुगतिप्रादयः इति सूत्रेण तत्र समासः भवति अनेन सह समासः भवति कारणम् अलम् इति गतिसंज्ञकः अव्ययशब्दः अस्ति अलम् इति अव्ययशब्दः गतिसंज्ञकः अस्ति तेन तस्य अनेन सूत्रेण किं भवति कुगतिप्रादयः इति सूत्रेण तत्र समासः भवति अनुस्वारस्य किं भवति मोनुस्वारः अनुस्वारस्य मकारः वस्तुतः अहं तत्र वस्तुतः एतदेव करणीयम् अहम् एतदेव स्थापयामि एवमस्ति एवं करोतु तदा किञ्चित् सरलं भवति अवगमनाय रैट् इदानीं मोनुस्वारः इति किं भवति अनुस्वारः भवति इदानीम् अत्र अनुस्वारः करणीयः अनुस्वारः भवति अलम् अनन्तरं करिष्णु
अलङ्करिष्णु इति भवति। तदनन्तरं किं भवति तस्य किं भवति तत्र एतेन सूत्रेण अनुस्वारस्य हि परसवर्णः इति सूत्रेण अलङ्करिष्णुः किं भवति अलङ्करिष्णुः इति भवति राइट। अलङ्करिष्णु इति भवति तस्मात् सुप्रत्ययरुत्ते विसर्गे अलङ्करिष्णुः इति रूपं भवति। सुप्रत्ययरुत्ते विसर्गे अलङ्करिष्णुः इति तत्र रूपं भवति राइट। एतावदस्ति तत्र सुप्रत्ययः अस्ति तत्र सुप्रत्ययरुत्ते विसर्गे तत्र सुप्रत्ययरुत्ते विसर्गे तत्र किं भवति अलङ्करिष्णुः इति रूपं भवति इति एतत् रूपं समाप्तं तत्र एवमस्ति। तर्हि अग्रिमं किमस्ति तर्हि अलम् उप तदभवत्। नेक्स्ट् उदाहरणं किमस्ति निराकृञ् इति अस्ति खलु। निलङ् निल निर नि नि निर आ उपसर्गपूर्वक कृ धातु निराकरोति तच्छीलः। निराकरोति यः निराकरणं करोति यत्किमपि वदति सः निराकरणं करोति न इत्येव मुखतः आयाति तर्हि तादृशः निराकरिष्णुः तादृशः निराकरिष्णुः इति उच्यते। यत्किमपि वदति प्रथमं मुखतः न इति भवति तर्हि तादृशः अस्ति निराकरिष्णुः इति भवति। तदनन्तरम् एवं भवति अभवत्। एतत् सर्वम् अन्यत् सर्वं यथा पूर्वं भवति तत्र नि अनन्तरं र अनन्तरं नीर मिलित्वा किं भवति निरा इति भवति। अनन्तरं कर् भवति अनन्तरम् इष्णु भवति। अनन्तरं किमर्थं कर् इति सार्वधातुक अर्धधातुक इति तर्हि अभवत् निराकरिष्णु निराकरिष्णु अरे किमर्थं न भवति निराकरिष्णु इति अभवत्। निराकरिष्णु इति रूपं भवति। तस्मात् सुप्रत्ययरुत्ते विसर्गे निराकरिष्णुः इति। निराकरोति तच्छीलः इति अस्ति। अग्रिमम् उदाहरणमस्ति जनि प्रादुर्भावे इति धातु वयम् इतः पूर्वं दृष्टवन्तः तेन कारणेन पुनः वक्तव्यं नास्ति। जनि धातु प्रादुर्भावे जायते। जनि प्रादुर्भावे इति तत्र अस्ति। जनि प्रादुर्भावे अस्ति इति कृत्वा तत्र किं भवति जन उपसर्गपूर्वक जन नै क्षम्यतां प्र उपसर्गपूर्वक जन धातु प्र उपसर्गपूर्वक जन धातु तस्मात् इष्णु प्रजायते तच्छीलः इत्यर्थे प्रजायते तच्छीलः इत्यर्थे रूपं भवति। अतः उत्पन्न होना यदा प्रजननं प्रजायते तच्छीलः इति जनि प्रादुर्भावे इति तत्र अनेन सूत्रेण इष्णुच् प्रत्ययः तत्र किं भवति मिलित्वा अत्र किमपि नास्ति प्रजनइष्णु अभवत् मिलित्वा प्रजनिष्णु। तस्मात् सुप्रत्ययरुत्ते विसर्गे प्रजनिष्णुः इति प्रजायते तच्छीलमिति। यदा अग्रिममस्ति पच धातु दुपचष्पाके इति अस्ति। दुपचष्पाके उत्त उपसर्गपूर्वक पच धातु उत्त उपसर्गपूर्वक पच धातु उत्तुपसर्गपूर्वक पच धातु उत्पचति तच्छीलः उत्पचति तच्छीलः इति। उत्पचति इत्युक्ते उत्तमं पाकं करोति तादृश स्वभाववान् इत्यर्थः। कस्य उत्पचिष्णुः कश्चन उत्पचिष्णुः भवति अर्थात् सम्यक् पाकं करोति तर्हि सः उत्पचिष्णुः इति अस्ति। उत्तमः पाचकः अथवा सम्यक् पाकं करोति इति स्वभावः यस्य अस्ति सः कः सः उत्पचिष्णु इति कर्तरि। तत्र किं भवति इष्णुच् प्रत्ययः तत्रापि एवमेवं भवति अभवत् तत्रैव एवं तत्र मिलित्वा एतदेवं मिलित्वा लिखति चेत् संयोगेन भवति उत्पचिष्णु उत्पचिष्णु
इति भवति सुप्रत्ययरुत्ते विसर्गे उत्पचिष्णुः इति रूपम्। स्पष्टम्? अग्रे गच्छामः। स्पष्टमस्ति, अत्र अधिकविवरणस्य आवश्यकता नास्ति। यः उन्मत्तः भवति सर्वदा, यदा केचन व्याकरणेन उन्मत्तः भवति, केचन संस्कृतेन उन्मत्तः भवति, भिन्नभिन्नविषयेण उन्मत्ताः भवन्ति, केचन मद्यपानेन उन्मत्ताः भवन्ति, तर्हि तादृशः भवति उन्माद्यति तच्छीलः इति तस्य पूर्वमेकमस्ति उत्पतिष्णुः। उत्पतति तच्छीलः। उत्पतिष्णुः इति उत्तमार्थे अस्ति। उत्पतिष्णुः नाम यः उपरि उपरि गन्तुं शीलः यस्य अस्ति सः उत्पतिष्णु इत्युच्यते। उत्पतति इति वदति खलु। उत्पतति तच्छीलः। उत्पतति इत्युक्ते उपरि उपरि गच्छति इति। पतति तस्य विपरीतार्थः भवति उत्पतति इति। तर्हि यदा उपरि उपरि गन्तुं स्वभावः यस्य अस्ति सः उत्पतिष्णुः इति। उत्त उपसर्गपूर्वक किं भवति? पत् धातु इष्णु अभवत् रूपम्। उत्पतिष्णु मिलित्वा उत्पतिष्णु अभवत्। उत्पतिष्णु इति भवति। उत्पतिष्णु तस्मात् सुप्रत्ययरुत्ते विसर्गे उत्पतिष्णु इति भवति। तस्मात् सुप्रत्ययरुत्ते विसर्गे उत्पतिष्णु इति रूपं भवति। अपरम् उदाहरणमस्ति मद धातु। मद तृप्तियोगे इति धातुः अस्ति। एतद् धातु वयम् इतः पूर्वं न दृष्टवन्तः इति मन्ये। मद धातु मद धातु अस्ति। मद किमस्ति? तृप्तियोगे च इति चुरादिगणे अस्ति। मद धातु अन्यत्रापि अस्ति। मादयते इति अस्ति चुरादिगण आत्मनेपदी सकर्मकसेट्। तत्र मादयते मादयेते मादयन्ते मादयसे मादयेथे मादयध्वे मादये मादयावहे मादयामहे इति सिद्धरूपं भवति तस्य। तत्र एवमस्ति। मादयान् इत्यादि उदाहरणानि भवन्ति तत्र। तर्हि मद धातोः अयं शब्दः भवति। तर्हि एवं पश्यामः वयं तस्यापि प्रक्रियां पश्यामः। तत्र एवमस्ति। एकक्षणं। पश्यतु, तत्रापि सेम् अस्ति। उद तत्र किमस्ति? उपसर्गः अस्ति। उत्त उपसर्गः अस्ति। उत्तुपसर्गपूर्वक मद धातु। तदनन्तरम् अनेन सूत्रेण प्रत्ययः इष्णुच् प्रत्ययः इष्णु भवति। उत्त इति अस्ति खलु। उत्त इत्यस्य किं भवति? तत्र एतेन सह तकारस्य मकारयोगस्थोष्टुनाशुः इति अनै किं भवति? अनुनासिकस्य इति सूत्रेण अत्र अनुनासिकः भवति। अनुनासिकः भवति चेत् किं भवति? उन्मद इति भवति। उन्मद इति भवति। उन्मद इष्णु मिलित्वा उन्मदिष्णु इति भवति। उन्मदिष्णु इति रूपं। सुप्रत्यये प्रथम एकवचने सुप्रत्ययरुत्ते विसर्गे उन्मदिष्णुः इत्युक्ते कः अर्थः? उन्माद्यति। यः उन्माद्यति इति अर्थात् उन्मत्तः भवति। उन्माद्यति तच्छीलः। उन्माद्यति तच्छीलः। उन्मत्तः भवति इति शीलं यस्य अस्ति सः उन्मदिष्णुः इति अस्ति। उन्मदिष्णुः इति। तर्हि इतोपि अग्रिम उदाहरणं रोचते तच्छीलः। रोचते तच्छीलः इति रोचिष्णुः रुचिकरं भवति। रुचिकरं सम्यक् व्यवहारं करोति, अन्यथा सम्यक् शैन् करोति, तर्हि तादृशः चमकने वाला रोचिष्णुः इति उच्यते। रोचिष्णुः इति तत्र रोचते तच्छीलः। रोचते तच्छीलः। रुचधातु कस्मिन् अर्थे भवति? रुचदीप्त दीप्तावभिप्रीतौ च
इति तत्र अस्ति खलु। किमस्ति रुच धातु कस्मिन् अर्थे? रुच दीप्तौ, दीप्तौ इति वयं वदामः, परन्तु पूर्णं रुच दीप्तौ अभिप्रीतौ च इति तत्र अस्ति। भुवादि प्रकरणे रोचते रोचेते रोचन्ते, रुच धातु दीप्ता अभिप्रीतौ च इति। अत्र प्रक्रिया तु किमपि वस्तुतः नास्ति। रुच धातु, रुच धातोः इष्णु, इष्णुचनेन सूत्रेण तत्र रुच धातु इष्णुच, तत्र किं भवति? इष्णुच प्रत्ययः भवति पुगन्तलघुपथस्य इति। बहुदिनानन्तरम् एतस्य सूत्रस्य उच्चारणम् अभवत्। पुगन्तलघुपथस्य इति उपधा गुणः। तर्हि रोच इष्णु इति भवति रोचिष्णु, रोचिष्णु इति प्रातिपदिकं। प्रथमा एकवचनं, सुप्रत्ययः, ऋत्वे विसर्गे रोचिष्णुः इति रूपं भवति। अपत्रपते, अपत्रपते इति, अपत्रपते तच्छीलः, यः लज्जाम् अनुभवति सर्वदा, तादृशस्वभाववान् इति। अपत्रपः, अपत्रपते, त्रपुष् धातु जानन्ति वा भवन्तः? त्रपुष् इति धातु। त्रपुष् लज्जाया, त्रपुष्, त्रपुष् इति धातु अस्ति, पश्यतु। त्रपुष् लज्जायाम् इति धातु अस्ति। त्रपते त्रपेते त्रपन्ते, त्रपसे त्रपेथे त्रपत्वे, त्रपे त्रपावहे त्रपामहे इति सिद्धरूपम्। आत्मनेपदी अकर्मक धातु सेट् तत्र भुवादिगणे अस्ति। तर्हि अप इति उपसर्गः, अप इति उपसर्गपूर्वक, अप इति उपसर्गपूर्वक धातु अस्ति। तत्र तत्र एवमस्ति, अप इति उपसर्गः, तदनन्तरं पुनः किं भवति? धातु अस्ति त्रप, त्रप धातु अस्ति। त्रप धातोः पुनः किं भवति? अपत्रप, अनन्तरं तत्र इष्णुच् इति भवति, इष्णुच् इति भवति। इष्णु मिलित्वा किं भवति? अपत्रपिष्णु इति भवति रूपम्। अपत्रपिष्णु इति प्रातिपदिकम्। अपत्रपिष्णु, अपत्रपिष्णु इत्युक्ते अपत्रपते, अपत्रपते तच्छीलः अपत्रपिष्णुः इति तस्य सुप्रत्यय ऋत्वे विसर्गे अपत्रपिष्णुः इति रूपं भवति। अग्रे वर्तिष्णुः, वर्तते तच्छीलः, वर्तते तच्छीलः, वर्तते तच्छीलः इति रहना होना इति तत्स्वभावः यस्य अस्ति सः वर्तिष्णुः भवति। वर्तिष्णुः। व्रतु वर्तने इति धातु वयं पूर्वं दृष्टवन्तः। व्रतु, व्रत धातु, व्रतु वर्तने इति धातु, तस्मात् इष्णुच् प्रत्ययः व्रत, व्रतष्णुः। तर्हि तत्र किं भवति? तत्र लघुपथगुणः भवति, ऋकारस्य गुणः भवति, आर्यो भवति। तर्हि किं भवति? वर्त इति भवति। वर्त इति भवति। वर्त प्लस इष्णु, वर्त अनन्तरम् इष्णु, लघुपदगुणः भवति चेत् वर्त इष्णु अनन्तरं वर्तिष्णु इति प्रातिपदिकं। तस्मात् सुप्रत्यय ऋत्वे विसर्गे वर्तिष्णुः इति रूपं भवति। एवमेवं वर्धिष्णु इति वृथ धातु, वृथु वर्धने इति धातु, वृथु वर्धने इति धातु पूर्वं पठितवन्तः वयं। वृथु वर्धने इति धातोः इष्णु च पुगन्धलघुपथगुणः व्रथ इष्णु, वर्ध इष्णु, वर्धिष्णु समानं। व्रत इव तत्र धकारः स्थापयति चेत् इदं रूपं भवति। तत्र पुनः तदनन्तरं पुनः सहिष्णु इति सह धातु, शः मर्षणे, शः मर्षणे इति तदपि इतः पूर्वम् अस्माभिः दृष्टधातुः अस्ति। शः मर्षणे इति धातु, तत्र सः इति धात्वादेः
सः पश्यतु भुवादिगणे अस्ति सह मर्षणे इति धातु सहते सहेते सहन्ते सहसे सहेते सहध्वे इति रूपं भवति। तर्हि सह धातु अस्ति, सह धातोः किं भवति सा ख अनन्तरं इष्णु इति भवति, सहिष्णु इति रूपं भवति। सहिष्णु सुप्रत्यय ऋत्वे विसर्गे सहिष्णुः इति प्रथम एकवचनं, राइट। तदनन्तरं पुनः अन्तिमम् उदाहरणं चर धातु। चर धातु, चर धातु चर गतिपक्षणयोः इति धातु। चर गतिपक्षणयोः पूर्वं दृष्टधातुः अस्ति चर धातु, चर गतिपक्षणयोः इति चर इति भवति। तर्हि किम् अस्ति चरति तच्छीलः, चरति तच्छीलः इति यदा चरिष्णुः भवति, इष्णु चरिष्णु इति भवति। चरिष्णु सुप्रत्यय ऋत्वे विसर्गे चरिष्णुः इति रूपं भवति। चरिष्णुः इति रूपम् इति एतस्य सूत्रस्य विवरणम् अत्र समाप्तं। किञ्चित् दीर्घं सूत्रमस्ति परन्तु सरलं सूत्रमस्ति। पुनः इति एतावदुक्त्वा वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति तत्र नेः छन्दसि इति सूत्रम्। नेः नेश्छन्दसि ण्यन्ताद् धातोः छन्दसि विषये तच्छीलादिषु कर्तृषु इष्णुच् प्रत्ययः भवति। सूत्रम् इष्णुच् प्रत्यय विधायकं सूत्रम्। पूर्वसूत्राद् इष्णुच् इति अनुवर्तते। पूर्वसूत्राद् इष्णुच् इति अनुवर्तते। कृत् इति अनुवर्तते। कृतति इति अस्ति। अधिकारः, एते सर्वे अधिकाराः प्रत्ययः परश्च आद्युदात्तश्च धातोः वर्तमाने आक्वे इत्यादि एते सर्वे अधिकाराः भवन्ति। एते सर्वे अधिकाराः भवन्ति। तर्हि अग्रे पश्यामः वयं। ण्यन्ताद् नेः इति अस्ति। नेः इति तत्र सूत्रे नेः इति पञ्चमी एकवचनं। नेः इति पञ्चमी एकवचनं। तत्र आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति तच्छील तद्धर्म तत्साधुकारिषु इति तत्र अधिकारः भवति। अलङ्कृतिषु अत्र इष्णुच् इति भवति। तर्हि तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु ण्यन्तधातुभ्यः छन्दसि तत्र किं भवति इष्णुच् प्रत्ययः भवति वेदे। वेदे प्रयोगः वैदिकः प्रयोगः वेदे भवन्ति। ण्यन्तधातुभ्यः तत्र एवं भवति। ण्यन्तधातुभ्यः निच् प्रत्ययान्तधातुभ्यः। सिद्धान्तकौमुद्यां विशेषतया तत्र किमपि नास्ति। सिद्धान्तकौमुदी तत्र विशेषतया विवरणं किमपि दत्तं नास्ति। अत्र वस्तुतः सिद्धान्तकौमुद्यां तत्र अस्ति प्रश्नः। अत्र विवरणे किञ्चित् अस्मिन् अत्र वयं पश्यामः। वीरुथः पारयिष्णवः इति तत्र एकम् उदाहरणमस्ति। छन्दसि इत्येव ने छन्दसि वीरुथः कुत्रचित् प्रयोगः अस्ति। पारयिष्णुः इति प्रयोगः अस्ति। भिन्नभिन्नप्रयोगाः भवन्ति। तत्र पश्यामः। भिन्नभिन्नपुस्तकेषु भिन्नभिन्नम् अस्ति। वीरुथः पारयिष्णवः इति ण्यन्तधातोः इष्णुच् स्यात् छन्दसि इत्यर्थः। अत्र पश्यतु प्रधातोः ण्यन्ताद् इष्णुचि नेः लोपं बाधित्वा अयामन्तत्वाल्लाय इति अय आदेशः। एतद् वैदिक प्रक्रिया अस्ति।
तत्र तेन कारणेन अहम् एतत् सूत्रम् इदानीम् अत्र अत्र एतस्य उदाहरणस्य एतत् न करिष्यामि, कारणम् एतत् स्वरप्रक्रियायाम् अयं विषयः वैदिकः प्रयोगः अस्ति। केवलं भवन्तः जानन्तु एतद् इष्णुच् प्रत्यये प्र धातोः पारयिष्णवः पारयिष्णवः इति रूपं भवति। यदि मूल किं कः अर्थः कः तत्र नेः छन्दसि तच्छील तद्धर्म तत्साधुकारिषु अर्थे ण्यन्तधातुभ्यः। कारणम् अत्र एकं सूत्रमस्ति आयादेश विधायकं सूत्रं, तद् स्वरप्रक्रियायां भवति, वैदिकस्वरप्रक्रियायां भवति। वदामि दर्शयामि, अहं प्रक्रियां दर्शयामि। प्र इति धातुः अस्ति, ण्यन्त धातु से ण्यन्त धातुभ्यः इष्टुच् प्रत्ययः भवति। प्र धातु अभी पुनः एषा समस्या मम अस्ति, प्र इति प्रेषयतु भो, प्र धातु तत्र यत्र दीर्घविषयः आयाति तर्हि मम दीर्घ इतः अपि गन्तुं शक्यते। प्र इति धातु दृश्यते अत्र, प्रपालनपूरणयोः इति धातु प्राप्तं मम अहम् अपर टेक्निक् यूस् कृतवान्। धातु न प्राप्तं चेत् अर्थं टैप् कृतवान्, तर्हि तद् आगतं। तर्हि पालन इति टैप् कृतवान्, तर्हि तद् प्र धातु आगतं तत्र। अस्तु, धन्यवादः। परन्तु अस्तु, तर्हि प्र इति धातु पश्यामः वयम्, अहं कापि कृतवान्। प्र इति धातु भवति, प्र इति धातोः प्र इति धातु, प्र धातोः कः प्रत्ययः अनेन सूत्रेण णिच् अस्ति, णिच् भवति। णिच् भवति चेत् णिच् अनन्तरम् इष्णुच् एवं भवति। प्रति प्र नि प्र इ भवति चेत् किं भवति? पा रि इति भवति, इष्णु इति भवति। पारि इष्णु, पारि इष्णु, पारि इष्णु इति स्थिते तत्र अयामन्दाल्वाय्येल् इति एकं सूत्रमस्ति, सूत्रं दर्शयामि अहं। तद् वैदिकप्रक्रिया अस्ति। किमस्ति? अयामन्दाल्वा, एतत् सूत्रमस्ति, पश्यतु, एतत् सूत्रमस्ति अयामन्दाल्वाये विष्णुषु। तदुच्चारणं किञ्चित् कठिनमस्ति, शृणोतु। त्रिष्णुषु इति अस्ति, त्रिष्णुषु इति। आम अन्त आलु आय इत्नु इष्णु, एतेभ्यः एते प्रत्ययाः आमन्त आलु आय इत्नु इष्णु इत्येतेषु परतः णेः अयादेशः भवति इति तत्र सूत्रस्य अर्थः। णेः अयादेशः भवति, अर्थात् इ इत्यस्य अयादेशः भवति, इ इत्यस्य अयादेशः भवति। णेः इति इ, तस्य अयादेशः भवति। अयादेशः भवति चेत् किं भवति? अयादेशः भवति चेत् पारयिष्णु इति भवति खलु। कथं भवति? पारि, तर्हि पा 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 ऋ इति अस्ति। इ इत्यस्य स्थाने कः आदेशः? अय आदेशः, इष्णु इति भवति। तर्हि मिलित्वा पारयिष्णु इति भवति। पश्यतु, पारयिष्णु इति, पारयिष्णु, पालनं स्वभावः यस्य अस्ति इति पारयिष्णु वैदिकप्रयोगः, वैदिकः प्रयोगः। पारयिष्णुः, पारयिष्णुः, पारयिष्णवः इति बहुवचनं तत्र दत्तमस्ति। वीरुधः पारयिष्णः इति वैदिकमन्त्रस्य कश्चन भागः अस्ति, सः तथा तत्र दत्तमस्ति। तावदेव पारयिष्णुः, बहुवचनं पारयिष्णवः, एकवचनं पारयिष्णुः इति भवति। यदा यदा तत्र सूनुः सूनु सूनवः इव अत्र भवति। पारयिष्णुः, पारयिष्णु, पारयिष्णुः।
एवमेवं तत्र तत्र धृ धातु अस्ति, धृ धातु अस्ति चेत् धारयिष्णुः इति प्रयोगः भवति। पृ धातु पारयिष्णु, धृ धातु धारयिष्णु, एवमेवं तस्य प्रयोगः भवति। अग्रिमं सूत्रमस्ति भुवश्च इति सूत्रम्। भुवश्च इति सूत्रम्। छन्दसि इत्येव भूधातोः अपि एवं भवति इति उक्तम्। भूधातोः अपि एवं भवति। भूधातोः तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु भूधातोः इष्णुच् प्रत्ययः भवति वेदे। वेदे भवति। भूधातोः अपि इष्णुच् प्रत्ययः भवति वेदे इति अस्ति। सूत्रार्थः स्पष्टः। तत्र भुवश्च इति सूत्रं। भुवः च इष्णुच् इति अनुवर्तते, छन्दसि इति अनुवर्तते, कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च धातोः वर्तमाने आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति तत्र अधिकारः। भवतेः धातोः इत्युक्ते भूधातोः छन्दसि विषये तच्छीलादिषु अर्थेषु इष्णुच् प्रत्ययः भवति इति अस्ति। भवतेः धातोः छन्दसि विषये तच्छीलादिषु अर्थेषु इष्णुच् प्रत्ययः भवति। तत्र किं भवति? तत्र छन्दसि इत्येव। तत्र एकम् उदाहरणमस्ति। तत्र भविष्णुः इति उदाहरणं। भविष्णुः यत्र यदा भवति सः स्वभावः अस्ति तस्य भविष्णुः इति होने का स्वभाव वाला इति भू धातु किमपि तत्र नास्ति। भविष्णुः इति शब्दः। कः धातुः? भू धातु इष्णुच्। भूधातोः इष्णुच् प्रत्ययः। भूधातोः इष्णुच् प्रत्ययः भवति चेत् तत्र गुणः सार्वधातुकगुणः भो अनन्तरम् इष्णु अनन्तरम् अवादेशः। अवादेशः भव अनन्तरम् इष्णु मिलित्वा भविष्णु। सुप्रत्ययरुत्वे विसर्गे भविष्णुः इति रूपं भवति। भविष्णुः इति। तत्र एकः प्रश्नः, कथं तर्हि किमस्ति? कथं तर्हि जगत्प्रभोरप्रभविष्णु वैष्णवम् इति प्रयोगः? कुत्रचित् कवेः प्रयोगः। अयं प्रयोगः कुत्र भवति इति उक्तं? वेदे एव भवति, छन्दसि इत्येव। परन्तु केनचित् कविना तत् किमस्ति? लौकिकप्रयोगे काव्ये अप्रभविष्णु इति प्रयोगं कृतवान् अस्ति। जगत्प्रभोरप्रभविष्णु वैष्णवम् इति कुत्रचित् काव्यादस्ति। अहं न जानामि कुत्र इति न स्मरामि। इदानीं मनोरमायां किमपि दत्तं वा इति पश्यामः। इदानीं न स्मरामि। नास्ति, तत्र नास्ति, अत्र किमपि नास्ति। अस्तु, तत्र तर्हि अप्रभविष्णु इति काव्ये कथम्? अयं प्रयोगः भविष्णुः इति प्रयोगः छन्दसि इत्येव अस्ति खलु। तर्हि कथं भवति इति चेत् तस्य उत्तरमस्ति निरङ्कुशाः कवयः इति उक्तं। कवीनाम् एवमस्ति, अङ्कुशः नास्ति। कवीनां किमस्ति? कवीनाम् एतत् उत्तरमपि विचित्रमस्ति। कवयः निरङ्कुशाः। तेषां कुत्रचित् नियन्त्रणं तथा नास्ति। अङ्कुशः नास्ति, नियन्त्रणं नास्ति। कवयः ते यथा इच्छन्ति तथा कर्तुं शक्नुवन्ति। तेषां स्वातन्त्र्यं। तेन कारणेन तत्र तेषाम् एतद् लाक् नास्ति। एतद् न करणीयं, तद् न करणीयम् इति किमपि नास्ति। तेन कारणेन निरङ्कुशाः कवयः इति प्रयोगः तेन। तर्हि तदेव तस्य उत्तरम्। अनन्तरम् अपरं तु एवमस्ति, चकारः अनुक्तसमुच्चयार्थः इति अस्ति। सूत्रे चकारः किमर्थं? चकारः अनुक्तानां धातूनामपि समुच्चयार्थः चकारः इति। अर्थात् किमस्ति? भुवश्च इत्यत्र चकारः यदि तत्र इष्णुच् विधानं करोति, तस्मात् कुतः? भूधातोः। तस्मात् अन्येभ्यः धातुभ्यः इति अनुक्तधातुभ्यः अनुक्तधातूनामपि समुच्चयार्थं तत्र चकारग्रहणम् इति अस्ति।
तेन किं भवति अन्येभ्यः धातुभ्यः अपि इष्णुच् प्रत्ययः भवति इति दर्शयति। यदा उदाहरणं भ्राजिष्णुः इति अस्ति। भ्राज धातु, भ्राज धातोः तत्र भ्राज धातोः भ्राजिष्णुः इति रूपं तत्र दर्शितमस्ति। भ्राजिष्णुरिति भ्राज धातोः भ्राजिष्णुः, भ्राजयिष्णु भ्राजिष्णु। एवं एवं क्षय, क्षि क्षये इति धातु, तस्मात् क्षयिष्णुः इत्यपि रूपं तत्र दत्तमस्ति। एवमेवं भवितुमर्हन्ति इति। परन्तु आचार्यस्य मतम् एतत् महत्त्वपूर्णं न एतद् भाष्ये दृष्टम्। अर्थात् एतत् यत्किमपि इदं प्रतिपादितम् एषः विषयः अनुक्तसमुच्चयार्थविषयः भाष्ये न। अनुक्त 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 समुच्चयार्थविषयः, यदा चकारो अनुक्तसमुच्चयार्थः इति यः विषयः अस्ति सः विषयः तु भाष्ये प्रतिपादितं नास्ति इति तस्य आशयः। इति तावत्पर्यन्तम् इदं सूत्रं समाप्तम्। अग्रिमं सूत्रं ग्लाजिस्थश्च क्ष्णुः इति सूत्रं। क्ष्णुः इति सूत्रं प्रत्ययः अस्ति, कृत् प्रत्ययः। कः प्रत्ययः अस्ति? क्ष्णु इति प्रत्ययः। क्ष्णु ग्ला धातु, जि धातु, स्था धातु। ग्ला धातु, जि धातु, स्था। ग्लाश्च जिश्च स्थाश्च तेषां समाहारद्वन्द्वः ग्लाजिस्थाः। तस्मात् ग्लाजिस्थः इति पञ्चमी एकवचनं। च इति अव्ययम्, प्रथमा एकवचनं। क्ष्णुः इति अस्ति, क्ष्णुः इति अस्ति। तत्र किमस्ति? तच्छील, तद्धर्म, तत्साधुकारिषु अर्थेषु ग्लै, जी, स्था। एवं चकारग्रहणेन भूधातोः अपि ग्रहणं करणीयं। भूधातोः किं भवति? क्ष्णु प्रत्ययः स्यात् इति अस्ति। क्ष्णु प्रत्ययः स्यात्। तत्र मम एवम् अस्ति। तत्र अस्मिन् पुस्तके अनन्तरम् अत्र कुत्रचित् भेदः अस्ति। अत्र छन्दसि इति निवृत्तम्। अत्र वस्तुतः गकारः अस्ति, घ्नुः इति सूत्रमस्ति। अत्र मुद्रणदोषः अस्ति इति मन्ये। तत्र क्ष्णुः इति न भवति, कारणं पदेपि नास्ति खलु, तत् पदान्तरमस्ति खलु, तेन कारणेन घ्नुः इति अस्ति। तदेव अहं मुद्रितपुस्तकेषु भवतां हस्ते पुस्तके किमस्ति लिखितं? गकारः अस्ति खलु, गकारः अस्ति। गकारः एव भवति, ककारः न भवति। ये मम स्क्रीन् केवलं तदेव दृष्ट्वा पठन्ति ते कृपया नोट् कुर्वन्तु। तत्र मुद्रणदोषः अस्ति। तत्र वस्तुतः प्रत्ययः अस्ति। कः प्रत्ययः? क्ष्णुः प्रत्ययः। एवमस्ति प्रत्ययः, एवमस्ति इति प्रत्ययः भवति। रैट्? तस्मात् तत्र अस्ति छन्दसि इति निवृत्तम्। अयं प्रयोगः छन्दसि इति नास्ति, लौकिकप्रयोगे अपि भवति। छन्दसि इति गिदयं न तु कित्। गिदयं गिद् अस्ति, अर्थात् गकारः इत् भवति। अत्र गित् अस्ति, गकारः इत् अस्ति, तदेव गिदयं न तु कित् इति लिखितमस्ति। गित् गकारः इत् भवति, अत्र ककारः न। तेन स्था ईत्वं न इत्यपि उक्तं। स्था ईत्वं न इत्युक्ते तत्र किमस्ति? गितयं घूमास्था गा पा जहादिसां हलि इति तत्र आकारस्य ईकारादेशः भवति खलु, कित् परे अस्ति चेत्। अत्र कित् परे नास्ति इति कृत्वा स्था धातोः ईत्वं न इति उक्तं तत्र। तेन स्था ईत्वं न। यदि कित् अस्ति चेत् ईत्वं भवति, कित् नास्ति इति ईत्वं न भवति। भूमास्था गा पा जहादिसां हलि इति सूत्रं तत्र। तेन तदेव तद् स्मारयति आचार्यः। तेन स्था इति ईत्वं न। अद्य एकैकम् उदाहरणं पश्यामः। तत्र
तत्र प्रथमम् उदाहरणं ग्लास्नुः, ग्लायति तच्छीलः, ग्लायति तच्छीलः, ग्लायति तच्छीलः इत्यर्थे ग्लास्नुः इति प्रयोगः। तत्र गकारः इत् भवति, गकारः इत् भवति, तर्हि प्रत्ययः कथं भवति? किं किं कः धातुः अस्ति? ग्लै हर्षक्षये वयं जानीमः। ग्लै ग्लै धातु बहुवारं दृष्टवन्तः। ग्लै हर्षक्षये इति धातु, ग्लै धातोः झृ प्रत्ययः। तर्हि ग्लै धातोः किं भवति? आते च उपदेश अशिति इति सूत्रेण तत्र किं भवति? आत्मं भवति, ग्लास्नु इति भवति, ग्लास्नु इति भवति। मिलित्वा अनेन सूत्रेण ग्लाजिस्तश्च इति सूत्रेण तत्र स्नु भवति, स्नु भवति चेत् मिलित्वा ग्लास्नु इति भवति। सुप्रत्ययः, सुप्रत्ययरुत्ते विसर्गे किं भवति? ग्लास्नुः इति रूपं। ग्लास्नुः इत्यस्य कः अर्थः? ग्लायति शीलमस्य। ग्लास्नु इति अस्ति। सु अनन्तरं तत्र ह्रस्वः आगतः इति मुद्रणं पुनः ग्लास्नुः इति सुप्रत्ययरुत्ते विसर्गे ग्लास्नुः, ग्लायति, ग्लायति तच्छीलः इति ग्लास्नुः इति भवति। तत्र पुनः अग्रिमं किमस्ति? तर्हि तथा भवत्। तदनन्तरं गित्वाद् न गुणः इति अस्ति। गित्वाद्, अरे कित् गित् कित् तदस्ति खलु। किङ् इति च इति सूत्रे, किङ् इति च इति सूत्रं भवन्तः स्मरन्ति खलु। तत्र कथं भवति? किङ् इति च तदस्ति क, तत्र भवन्तः सूत्रं कित् ङित् अस्ति। कथं मुद्रणं करणीयं भवति? किङिति इति कथं मुद्रणं कुर्मः? कि एषा महती समस्या अस्ति। क अनन्तरं ङ अनन्तरं इ। कथञ्चित् आगतं किङ् इति च इति आगतं। पश्यतु अत्र एवमस्ति किङ् इति च इति। पश्यतु अत्र कित्त गित्त ङित्त प्रत्ययस्य उपस्थितौ प्रदर्शित्यते इति। एतदेकवारं स्मरन्तु भवन्तः। तद् तदर्थमेव पश्यतु सूत्रार्थः एवमस्ति। किङ् इति च इत्यस्य कित्त गित्त ङित्त इति त्रयमस्ति। तत्र ककारः गकारः ङकारः इत्संज्ञकः भवति चेत् तत्र गुणवृद्धिनिषेधः अस्ति, गुणवृद्धिनिषेधः अस्ति। तर्हि अत्र सूत्रं गित् अस्ति। गित्वात् न गुणः इत्युक्ते किङ् इति च इति सूत्रेण तत्र गुणनिषेधः भवति इत्यर्थः। अन्यथा सार्वधातुकगुणः भवति इति अर्थः। कः धातुः? जि धातुः। जिष्णुः जयति, जयति तच्छीलः, जयति तच्छीलः इति जिष्णुः, जयति तच्छीलः इति जिष्णुः। जी धातु, जी धातोः कः प्रत्ययः? स्नु प्रत्ययः। तर्हि सार्वधातुकगुणः न भवति, कारणं तत्र गित् अस्ति इति कृत्वा तत्र गुणः न भवति। तर्हि तत्र किं भवति? आदेशप्रत्ययोः इति सूत्रेण सकारस्य षकारादेशः जिष्णु इति भवति। तस्मात् सुप्रत्ययः कृत्वे विसर्गे जिष्णुः इति रूपं भवति। जिष्णुः इति। राइट? स्पष्टमभवत्? अग्रे गच्छामः। स्था धातु, स्था धातु, स्था गति निवृत्तौ इति धातु।
ष्ठागति निवृत्तो तदपि इतः पूर्वं दृष्टम् इति कृत्वा न पश्यामः। स्था धातु, स्था धातोः घ्नु इति भवति। स्था धातोः तत्र किं भवति? स्था इति तत्र एवं पूर्वम् उक्तमस्ति, गित् अस्ति न कित्, तेन कारणेन तत्र ईत्वं न भवति। तर्हि तत्र किं भवति? स्था स्नु तदेव भवति, स्था स्नु इति भवति। तस्मात् सुप्रत्यये रुक्ते विसर्गे स्था स्नुः इति तिष्ठति तच्छीलः, तिष्ठति तच्छीलः इति स्था स्नुः। बहुकालं यावत् यः तिष्ठति तादृश स्वभावः अस्ति यस्य, सः स्था स्नुः भवति। यदा वयं स्थाणु इत्यादि वयं वदामः खलु, तद् स्था स्नुः इति। तत्र पश्यामः तर्हि अग्रे जिष्णुः अभवत्, स्नास्नुः अभवत्, चाद्भुवः, चाद्भुवः, श्रुकः किति इति अस्ति इत्यत्र गकार प्रश्लेषात् न इट्, इडागमः न भवति इति। तत्र तत्र किति इत्यत्र की गति इति पठनीयम् इति गकार प्रश्लेषात् न इट् इति अस्ति। इट् निषेधकसूत्रमस्ति खलु, श्रुकाः, श्रुकाः किति इति। तत्र किति इत्यत्र गकारः अपि प्रश्लिष्टः अस्ति, प्रश्लिष्टः अस्ति गकारः अपि, किति गिति च इत्यर्थः स्वीकरणीयः। शुल्काः किति इत्यत्र कित् परे तेन सह गित् परे इत्यपि अर्थः स्वीकरणीयः। तेन कारणेन यदि कित् गित् भवति चेत् तत्र इटागमः न भवति, गकार प्रश्लेषात् इटागमः न भवति, अन्यथा तत्र इटागमः भवितुमर्हति स्म। तर्हि तत्र इटागमः न भवति इति उक्तम्। इट् निषेधः भवति, इट् निषेधः भवति इति कृत्वा भू स्नु, भू स्नु इति भूष्णुः इति रूपं भवति, भूष्णुः। गुणादिकं किमपि न भवति, गुण इट् इत्यादिकं न भवति, किं भवति? भू स्नु इति भवति, मिलित्वा तत्र तत्र भूष्णु इति भवति, भूष्णु इति भवति, सकारस्य षत्वं भवति, तर्हि भूष्णुः इति भवति। भूष्णुः इति रूपं, रैट्? इतोपि किञ्चित् विवरणमस्ति तत्र, तदपि पश्यामः वयम्। एकवार्तिकमस्ति, दंशे छन्दसि उपसंख्यानम् इति वार्तिकम्। दंशेः छन्दसि उपसंख्यानम् इति अस्ति। अर्थात् वेदे, वेदविषये दंशधातोः स्नु प्रत्ययः, झ्नु प्रत्ययः भवति इति उपसंख्यानं कर्तव्यम्। दंशधातोः इति दंश दंशने इति धातुः अस्ति। यदा दंशनं यस्य स्वभावः अस्ति, यदा शुनकादयः, शुनकादयः भवन्ति खलु, दंशनं स्वभावः भवति, सर्पः, शुनकः इत्यादि, तत्र दंशनं स्वभावः यस्य अस्ति तादृश पशवः इत्यर्थे तत्र दंक्ष्णवः इति रूपमस्ति। दंक्ष्णवः पशवः, दंक्ष्णवः पशवः वैदिकप्रयोगः वेदे भवति। तर्हि तत्र दंश धातुः अस्ति, दंश दंशने। दंश दंशने इति धातुः अस्ति, पश्यतु तत्र भुवादिगणे अस्ति, दंश दंशने इति। दशति दशतः दशन्ति, दशसि दशतः दशत, दशामि दशावः दश। तत्र एवमस्ति दशति इति प्रयोगः। तर्हि कथं प्रक्रिया भवति? दंश, दंश इति भवति, तत्र वस्तुतः नकारः अस्ति, दंश इति, द मूलधातु किमस्ति? द न श,
दनश इति भवति तत्र अनुस्वारः आगतः अस्ति दनश दंश अस्ति धातु तत्र झृ प्रत्ययः एवं तिष्ठति तत्र किं भवति अहं बुद्ध्या एतदेव उक्तवान् कारणं तत्र अनुनासिकस्य लोपः तद् भवति खलु अनुनासिकस्य अनिदितां हल उपधायाः किङिति इति तत्र नकारस्य लोपः भवति तर्हि दश इति भवति दश स्नु एकक्षणं दश स्नु इति दश स्नु इति अस्ति दश स्नु इति स्थिते तत्र किं भवति इदानीं तस्य नकारस्य लोपः जातः तत्र क्षम्यतां ककारादेशः भवति खलु एकक्षणं दनश इति अस्ति तत्र एकक्षणम् अत्र कित् अस्ति ओ रैट् रैट् ओके ओके अनिदितां हल उपधायाः किङिति इति न भवति किमर्थम् इत्युक्ते तत्र कित् नास्ति यस् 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 दनशि तर्हि अग्रे अग्रिमनियमः अस्ति तत्र तत्र षकारादेशः भवति व्रश्च भ्रश्च सृज मृज यजराज इति सूत्रेण तत्र किं भवति षकारादेशः भवति षकारस्य पुनः षडोः कः सि इति सूत्रेण ककारादेशः भवति तत्र एकवारम् एकक्षणं द अभवत् न अभवत् तदनन्तरं षकारस्य स्थाने किं भवति षकारादेशः भवति खलु षकारादेशः भवति रैट् तदनन्तरं किं भवति इदानीं तत्र किं भवति इदानीम् अग्रे षडोः कः सि इति सूत्रेण तत्र किं भवति षकारस्य स्थाने ककारादेशः भवति रैट् मध्ये कोऽपि आगतः मम लिङ्क् गतं द न क रैट् अनन्तरं इदानीम् तत्र दन्क इति भवति नकारस्य अनुस्वारस्य परसवर्णः तर्हि किं भवति द अनन्तरं ङ अनन्तरं क इति भवति तस्मात् स्नु इति भवति रैट् द ङ क स्नु इति भवति इदानीम् आदेशप्रत्ययोः इति सूत्रेण तत्र सकारस्य षकारादेशः तर्हि द ङ अनन्तरं क अनन्तरं श्नु इति भवति रैट् एवं भवति रैट् तदनन्तरं नकारस्य नकारादेशः रैट् इदानीं नकारस्य पुनः नकारादेशः भवति तर्हि तत्र षकारस्य तत्र किं भवति तत्र आदेशप्रत्यये षत्वं भवति नकारस्य नकारादेशः भवति तर्हि पुनः एकवारं पुनः मुद्रणं करणीयं ङ क श्नु इति भवति श्नु इति भवति रैट् इदानीं ककारशकारयोः क्ष इति भवति ककारक्षकारयोः द
द ङ ङ अनन्तरं किं भवति अकारशकारयोः क्ष अनन्तरं न उ नु अभवत् न दङ्क्ष्णु इति अभवत् किञ्चित् दीर्घा प्रक्रिया दङ्क्ष्णु इति भवति इदानीम् अभवत् तस्मात् सुप्रत्यये रुत्वे विसर्गे दङ्क्ष्णुः इति रूपं भवति दङ्क्ष्णुः इति तत्र भवति दङ्क्ष्णुः दङ्क्ष्णुः दङ्क्ष्णवः इति सिद्धरूपं भवति राइट दीर्घा प्रक्रिया यदि शक्नोति चेत् एकवारं तत्र गणे स्थापयति चेत् वरम् इति मन्ये किञ्चित् दीर्घम् अस्ति अस्तु अस्तु इदानीं वयम् अत्र तिष्ठामः शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।